ओम ध्रुवंतेरा ओम पर्वतैवाविशाचलिः इन्द्रैवेह ध्रुवस्तुष्ठा यः राष्ट्रमुधारया अभितिष्ठप्रदं यतः अधरे सन्ति शत्रवः इन्द्रैव वृत्रः तिष्ठा अभः क्षेत्राणि सञ्जयन् इन्द्रहेणमधीधरत् ध्रुवं ध्रुवेण हविषाः तस्मै देवाधिब्रवन् अयं च ब्रह्मणस्पतिः। తీసుకుంటండి। ओम ध्रुवंदे राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इंद्रश्च अग्निश्च राष्ट्रं धारयतां ध्रुवम् पर्वतैवाविशाचलिः इन्द्रैवेह ध्रुवस्तुष्ठा यः राष्ट्रमुधारया अभितिष्ठप्रदं यतः अधरे सन्ति शत्रवः इन्द्रैव वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रहेणमधीधरत् ध्रुवं ध्रुवेण हविषाः तस्मै देवा अधिब्रवन् अयं च ब्रह्मणस्पतिः। ఒకసారి లోపలికి వచ్చేసి